ओम। अद्यतन कक्षा शास्त्री प्रथम वर्षस्य कृते आयोजिता वर्तते। शास्त्री प्रथम वर्षे ये छात्राः व्याकरण विषयं न आदाय साहित्यादि विषयम् आदाय पठन्ति तेषां कृते अनिवार्य प्रथम पत्रं संस्कृत व्याकरणं वर्तते। तत्र लघु सिद्धांत कौमुदी इति पुस्तकं निर्धारितं वर्तते। तस्य पुस्तकस्य समास प्रकरणं, कारक प्रकरणं, संधि प्रकरणं च विशेषेण पठनीयं वर्तते। इदानीं संधि प्रकरणस्य सिद्धि प्रक्रिया अत्र क्रियते। एतस्मिन् क्रमे अद्य विष्णोऽव इति प्रयोगः साधनीयः वर्तते। तर्हि विष्णोऽव इत्यस्य संधि विच्छेदः प्रथमं क्रियते। विष्णोजोर अव इत्यत्र एचो अयवायावः इत्यनेन सूत्रेण प्रथमम् अब आदेशे प्राप्ते तं प्रबाध्य एङ्गः पदान्तादति इत्यनेन सूत्रेण पूर्वरूप एकादेशे कृते विष्णोव इति साधुः। इतः परम् अग्रिमः प्रयोगः हरेव, हरे जोर अव इत्यत्रापि प्रथमम् एचो अयवायावः इत्यनेन सूत्रेण अय आदेशे प्राप्ते तं प्रबाध्य एङ्गः पदान्तादति इत्यनेन सूत्रेण पूर्वरूपे कृते हरेव इति साधुः। अग्रिमः प्रयोगः वर्तते गो अग्रम इत्यस्य संधि विच्छेदः गो जोर अग्रम इत्यत्र सर्वत्र विभाषा गोः इत्यनेन सूत्रेण प्रकृति भावे कृते गो अग्रम इति साधुः। अनेन सूत्रेण वैकल्पिके प्रकृति भावे कृते गो अग्रम इति सिद्ध्यति। प्रकृति भाव अभाव पक्षे पूर्व सूत्रेण अर्थात एङ्गः पदान्तादति इत्यनेन सूत्रेण पूर्वरूप एकादेशे कृते गो अग्रम इति साधुः। अग्रिमः प्रयोगः वर्तते गवाग्रम इत्यस्य संधि विच्छेदः गोजोर अग्रम इत्यत्र प्रथमम् अनेकाल सित्सर्वस्य इङ्गिच्च इत्यनयोः सूत्रयोः सहयोगेन अभङ्गस्फोटायनस्य इत्यनेन सूत्रेण गो घटक ओकारस्य स्थाने वैकल्पिके अवादेशे कृते ग अब अग्रम, ग अवंग अग्रम इत्यत्र हलन्त्यम् इत्यनेन अंगकारस्य इत्संज्ञायां तस्य लोपः इत्यनेन लोपे कृते ग अब अग्रम इत्यत्र अकः सवर्णे दीर्घः इत्यनेन दीर्घे कृते गवाग्रम इति साधुः। अभंगाभाव पक्षे गोजोर अग्रम इत्यत्र एङ्गः पदान्तादति इत्यनेन पूर्वरूप एकादेशे कृते
गोऽग्रम् इति साधुः। अनेन प्रकारेण अग्रिमः प्रयोगः गवेन्द्रः वर्तते इत्यस्य सन्धिविच्छेदः क्रियते गोजोर् इन्द्रः इत्यत्र प्रथमम् एचो अवयवः इत्यनेन सूत्रेण अव आदेशे प्राप्ते तं प्रबाध्य इन्द्रे च इत्यनेन सूत्रेण गो घटक उकारस्य स्थाने अवंग आदेशे ग अवंग इन्द्रः इत्यत्र अवंग घटक अंगकारस्य हलन्त्यम् इत्यनेन इत संज्ञायां तस्य लोपः इत्यनेन इत संज्ञक अंगकारस्य लोपे ग अव इन्द्रः इत्यत्र व घटक अकारस्य इंद्र घटक इकारस्य च स्थाने आदेश स्थानयोः आन्तरतम्यात् गुणकादेशे एकारे कृते गवेन्द्रः इति साधुः। अनेन प्रकारेण गवेन्द्रः इत्यस्य सिद्धिः भवति। पुनः प्रकृतिभाव संधि प्रकरणस्य प्रारम्भः भविष्यति अग्रिम कक्षायाम्। इतः परं मया विरम्यते। ओम।